श्रीगुरुभ्यो नमः। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। सिद्धान्तबिन्दुग्रन्थस्य पङ्क्तिशः अध्ययनं क्रियमाणं वर्तते। ह्यस्तने पाठे केचन प्रश्नाः पश्चात्ताः सन्ति। यथाशक्ति तेषाम् उत्तरं वक्तुं प्रयतिष्ये। व्यक्तिजातिभेदेन केचन अंशाः उक्ताः ते स्पष्टं न अवगताः। पुनः निरूप्यताम् इति वर्तते। तत्र व्यक्तिजातिभेदेन केचन अंशाः के उक्ताः स्युः इति अहं किञ्चित् चिन्तयामि। घटपदस्य घटत्वावच्छिन्ने शक्तिः, घटत्वं जातिः, घटत्वरूपा जातिः समवायसम्बन्धेन यस्यां व्यक्तौ वर्तते सा व्यक्तिः घटव्यक्तिरिति। घटत्वम् इति जातिः, घटः इति व्यक्तिः, जातिः व्यक्तौ तिष्ठति। घटपदस्य कोऽर्थः? न घटव्यक्तिमात्रं न वा घटत्वजातिमात्रं। तार्किकमतम् अनुसृत्य इदं मया उच्यते। घटपदस्य घटव्यक्तिः इति एतावानेव शक्यार्थो न, घटत्वजातिमात्रम् अपि शक्यार्थो न, किन्तु घटत्वविशिष्टः घटः एव घटपदस्य अर्थः। अर्थः इत्युक्ते शक्यार्थः। घटपदस्य घटत्वावच्छिन्ने शक्तिः। तथापि घटे घटत्वं वर्तते इति यदा वयं प्रयोगं कुर्मः तदानीं घटपदस्य व्यक्तिमात्रपरत्वं स्वीकर्तव्यं भवति इति ह्यः कश्चित् विषयः आगतः। प्रायः इमं सन्दर्भम् अधिकृत्य अयं प्रश्नः अस्ति इति अहं चिन्तयामि। तदनुसारेण मया किञ्चित् निरूपितम्। पश्चादेकः प्रश्नः अस्ति, वाच्यार्थः लक्ष्यार्थः इत्यनयोः कः अर्थः, कः भेदः इति। तत्र तावत् शब्दवृत्तिः विविधा, शक्तिः लक्षणा च। केषाञ्चित् मते गौणीवृत्तिः इति अपरा वृत्तिर्वर्तते, व्यञ्जनावृत्तिरित्यपि अपरा वृत्तिर्वर्तते। किन्तु गौण्याः व्यञ्जनायाश्च लक्षणायाम् अन्तर्भावं कृत्वा तार्किकरीत्या इदम् उच्यते मया। शब्दवृत्तिः द्विविधा, शक्तिः लक्षणा च। शक्त्या वृत्त्या यः अर्थः प्रतीयते सः वाच्यार्थः इत्युच्यते। लक्षणया यः अर्थः प्रतीयते सः लक्ष्यार्थः इति उच्यते। इदानीं काश्चन श्रुतयः उदाहृताः। तासु श्रुतिषु याभिः श्रुतिभिः यत्किञ्चित् विशेषणविशिष्टं चैतन्यं बोध्यते ताभिः श्रुतिभिः तत्पदस्य वा त्वं पदस्य वा वाच्यार्थो बोध्यते। विशेषणानि सर्वाणि परित्यज्य विशेष्यमात्रं शुद्धचैतन्यं याभिः श्रुतिभिः बोध्यते ताः श्रुतयः लक्ष्यार्थं बोधयन्ति इति व्यवहारो वर्तते। तथा च सगुणब्रह्मबोधकाः, सगुणचैतन्यबोधकाः श्रुतिविशेषाः वाच्यार्थपराः। शुद्धं चैतन्यं याभिः श्रुतिभिः बोध्यते तासां श्रुतीनां लक्ष्यस्वबोधकत्वम् इति स्वीकर्तुं शक्यते। पश्चादेकः प्रश्नः आसीत्, वेदान्तशास्त्रश्रवणालसाः इत्यत्र कथम् अर्थो वक्तव्यः इति। वेदान्तशास्त्रं किम् इति पूर्वं निरूपितं। वेदान्तशास्त्रस्य श्रवणं वेदान्तशास्त्रश्रवणं। वेदान्तशास्त्रश्रवणे अलसाः
वेदान्तशास्त्रश्रवणालसाः इति सामान्यतः अत्र विग्रहः वक्तुं शक्यते। ततः परं कः लाक्षणिकार्थः कः शक्यार्थः इति कथं ज्ञातव्यम् इति एकः प्रश्नो वर्तते। एतद्विषये अग्रिमेषु ग्रन्थभागेषु विस्तरेण निरूपणं वर्तते इति कृत्वा अहम् अधुना तत् विस्तरेण न उपपादयामि। अनन्तरम् एकः प्रश्नः वर्तते, तत्पदार्थः अन्यतः कदाचित् असिद्धश्चेदपि त्वं पदार्थस्तु सिद्ध एव किल, अतः अवान्तरवाक्येन त्वं पदार्थः न बोद्धव्यः इति प्रश्नः वर्तते। प्रायः अस्य उत्तरं ह्यस्तनकक्ष्यायां मया दत्तमेव, पुनः स्मारयामि। त्वं पदार्थोऽपि न सिद्धो वर्तते। त्वं पदार्थविषयिणी भ्रान्तिरस्माकं वर्तते। शरीरादिभ्यः व्यतिरिक्तः त्वं पदार्थः न अवगतो वर्तते। अतः त्वं पदार्थः कः, इन्द्रियं वा मनः वा शरीरं वा तदतिरिक्तं वा इति एतावता अपि अद्यापि निर्णयो नास्ति। सः निर्णयः शास्त्रादेव भविष्यति। अयं विचारः अद्य पुनः पाठे आगच्छति, तत्काले विस्तरेण पश्यामः। एतावन्तः प्रश्नाः अत्र समूहे दृश्यन्ते। इतः परं संक्षेपेण ह्यः अस्माभिः किं पठितम् इति किञ्चित् स्मारयित्वा अद्यतनं विचारं पश्यामः। ह्यः अस्माभिः इदम् अवगतं यत् वाक्यार्थज्ञानम् अपेक्षितं चेत् तत्प्राक् पदार्थोपस्थितिः अपेक्षिता। पदार्थोपस्थितिर्नाम पदार्थविषयकं स्मरणात्मकं ज्ञानं, तच्च पदज्ञानजन्यं वर्तते। तर्हि तत्त्वमसि इति वाक्यस्य अर्थः ज्ञातव्यः चेत् आदौ त्वं पदस्य कोऽर्थः तत्पदस्य कोऽर्थः इति ज्ञातव्यं वर्तते। तत्पदार्थः त्वं पदार्थश्च शास्त्रेणैव बोधनीयौ द्वौ अपि पदार्थौ यूप आहवनीयादि पदार्थवत् इत्यपि दृष्टम्। ततश्च तत्पदस्य शक्यार्थः यतो वा इमानि भूतानि इति श्रुत्या बोधितः। तत्पदस्य लक्ष्यार्थः सत्यं ज्ञानम् इत्यादि श्रुत्या बोधितः इति दृष्टम्। त्वं पदस्य शक्यार्थः तद्यथा महामत्स्यः इत्यादि श्रुत्या बोधितः। त्वं पदस्य लक्ष्यार्थः योऽयं विज्ञानमयः प्राणेषु न दृष्टेर्द्रष्टारं पश्येः इत्यादिभिः श्रुतिभिः बोधितः। तथा च आदौ अवान्तरवाक्येभ्यः तत्पदस्य त्वं पदस्य च अर्थं ज्ञात्वा वाच्यार्थयोः अभेदः नोपपद्यते इति कृत्वा लक्षणया पदार्थस्मरणरूपा उपस्थितिः सम्पादनीया वर्तते। अयं तान्त्रिकः क्लेशः जायमानः वर्तते। अहम् आयोजकान् निवेदयामि, कः क्लेशः इति सम्यक् अन्विष्य तं क्लेशं परिहर्तुं यत्नं कुर्वन्तु इति। अस्तु, तत्त्वमस्यादि महावाक्यं श्रुत्वा आदौ तत्पदस्य त्वं पदस्य च शक्यार्थः उपस्थितो भवति। ततश्च लक्षणया लक्ष्यार्थः उपस्थितो भवति। तयोश्च अभेदः वाक्यार्थे प्रतीयते। तत्र शुद्धचैतन्यस्य स्मरणात्मिका उपस्थितिर्भवति इत्युक्तम्। किन्तु स्मरणात्मिका उपस्थितिर्भवेत् चेत् पूर्वम् अनुभवः भवेत्। अवान्तरवाक्येन लक्ष्यार्थः अनुभूतः इति यदि नाङ्गीक्रियते तर्हि अन्या एका रीतिर्वर्तते। सुषुप्तौ असम्प्रज्ञातसमाधौ च शुद्धं चैतन्यम् अनुभूतं वर्तते, तत् इदानीं स्मर्तुं शक्यते इति एका रीतिः। सुषुप्तावपि शुद्धचैतन्यानुभवो नास्ति इति यदि उच्येत तर्हि अपरा रीतिः अपि आश्रयितुं शक्यते। सा रीतिः अस्माभिः दृष्टा।
सत्यं ज्ञानमनन्तम् इत्यादि वाक्यानां विशिष्टे ब्रह्मणि तात्पर्यं चेदपि महावाक्यार्थबोध जननावसरे तात्पर्यानुसारेण विशेष्यमात्रस्य विशेष्यमात्रे संस्कारोद्बोधः भवति। अतः विशेष्यमात्रस्य उपस्थितिर्भवितुम् अर्हति। अयं च पन्थाः तार्किकाणामपि सम्मतः इत्येतत् प्रदर्श्यते। आकाशादिपदादपि निर्विकल्पकं स्मरणम् इच्छन्ति, तत्र को हेतुः तात्पर्याधीनत्वात् शब्दवृत्तेः इति। तत्पश्चात् यतः शुद्धचैतन्यानुभवः तत्त्वमस्यादि महावाक्येन जायते, अतः प्राभाकरस्य मतम् अपि निराकृतं भवति इत्यपि अस्माभिः चिन्तनीयम्। तदनन्तरं प्रश्नः आगतः, अवान्तरवाक्येन यदेव बोध्यते तदेव यदि महावाक्येनापि बोध्यते तर्हि महावाक्यस्य ज्ञातज्ञापकत्वेन अप्रामाण्यं स्यात् इति। तत्र समाधानमुक्तं, कश्चित् भेदो वर्तते। अवान्तरवाक्येन यदा अवान्तरवाक्यजन्यं यत् ज्ञानं तत् परोक्षज्ञानं। किञ्च यद्यपि आत्मा तत्र विषयः, तथापि आत्मनः अद्वितीयत्वं तावतापि न गृह्यते। महावाक्यजन्यज्ञानं तु अपरोक्षज्ञानं, किञ्च आत्मनः अद्वितीयत्वम् अपि तावता सिद्ध्यति इति एतत् अस्माभिः ह्यः दृष्टं वर्तते। तथा च महावाक्यस्य लक्षणया लभ्यः यः अर्थः शुद्धचैतन्यरूपः, अतएव महावाक्यम् अखण्डार्थम्, महावाक्येन अखण्डः कश्चिदर्थो बोध्यते इत्युक्ते किं नाम अखण्डार्थत्वं? संसर्ग अविषयक ज्ञानजनकत्वं महावाक्यस्य वर्तते। महावाक्यस्य यः अर्थः तस्मिन् अर्थे कोऽपि अंशः प्रकारतया न भासते। प्रकारः न भासते इति कृत्वा प्रकारस्य विशेष्येन सह संसर्गोऽपि न भासते। संसर्ग अविषयकं ज्ञानं जनयति महावाक्यम् इति कृत्वा महावाक्यस्य अखण्डार्थबोधजनकत्वं वर्तते इति। लक्ष्यस्य च अर्थस्य एकत्वात् निर्धर्मकत्वात् अखण्डार्थता इति। पदजन्यस्मरणस्य निर्विकल्पकवाक्यार्थानुकूलस्य निर्विकल्पकत्वम् अनुभववदेव अविरुद्धम्। पश्यन्तु, वाक्यार्थः यदि निर्विकल्पकः अपेक्षितः तर्हि तादृशवाक्यार्थजनकं यत् पदस्मरणं, पदज्ञानजन्यस्मरणम् इत्युक्ते पदार्थोपस्थितिः, सा पदार्थोपस्थितिः स्मरणात्मिका अपि तस्याः अपि निर्विकल्पकत्वम् एव इष्टम्। अनुभववदेव यथा वाक्यार्थानुभवः शुद्धं विषयीकरोति, यथा तस्य अनुभवस्य निर्विकल्पकत्वं, तद्वत् तज्जनकस्य पदार्थस्मरणस्य अपि निर्विकल्पकत्वम् एव स्वीकर्तव्यम्। तत्र कारणं वदन्ति, सविकल्पकवाक्यार्थबोधे च सविकल्पकपदार्थोपस्थितिः अंगम्, निर्विकल्पकवाक्यार्थबोधे च निर्विकल्पकपदार्थोपस्थितिः अंगम्। अंगम नाम जनकम्। सविकल्पकवाक्यार्थबोधस्य सविकल्पकपदार्थोपस्थितिः जनिका, निर्विकल्पकवाक्यार्थबोधं प्रति निर्विकल्पकपदार्थोपस्थितिः जनिका इति। प्रकृते च निर्विकल्पको वाक्यार्थबोधः तर्हि तज्जनकस्य पदार्थस्मरणस्यापि निर्विकल्पकत्वं स्वीकर्तव्यम्। अस्तु, प्रकृते च निर्विकल्पको वाक्यार्थबोधः तस्यैव प्रमात्वेन अज्ञाननिवर्तनसामर्थ्यात् इति एका गभीरा पंक्तिर्वर्तते। प्रकृतस्थले निर्विकल्पकवाक्यार्थबोधो जायते
तस्य निर्विकल्पकवाक्यार्थबोधस्य एव प्रमात्वं वर्तते इति ग्रन्थकारैरुक्तम्। इदमत्र अवधेयमस्ति अस्माभिः यत् निर्विकल्पकस्य अनुभवस्य प्रमात्वम् अपि नास्ति, भ्रमत्वम् अपि नास्ति इति तार्किकाः वदन्ति। न प्रमा नापि भ्रमस्यात् निर्विकल्पकम् इति मुक्तावल्यादौ पठितम्। अत्र मधुसूदन सरस्वती स्वामिपादैः तस्यैव प्रमात्वेन अज्ञाननिवर्तकत्वम् उच्यते। तत् कथं संगमनीयम् इत्युक्ते प्रमानामका इति ज्ञातव्यम्। तार्किकैस्तु तद्वति तत्प्रकारकज्ञानं प्रमा इत्युच्यते, किन्तु अस्माकं मते अबाधितार्थविषयकं ज्ञानं प्रमा इति परिभाषादौ अस्माभिः पठितम्। अबाधितार्थविषयकत्वेन एव ज्ञानस्य प्रमात्वम्। यदि तत्त्वमस्यादि महावाक्यजन्यबोधे आत्मनि विशेषणतया किञ्चित् भासेत तर्हि तस्य विशेषणस्य विशेषणसंसर्गस्य च विशेषणसंसर्गः विशेष्ये भासेत। आत्मा विशेष्यतया भासते, तत्र कश्चिदंशः प्रकारतया भासते, तस्य प्रकारतया भासमानस्य विशेषणस्य संसर्गोऽपि आत्मनि भासते इति कृत्वा पदार्थत्रयं भासेत। प्रकारः कश्चित्, प्रकारसंसर्गः आत्मा च। यदि एवं स्वीक्रियेत तर्हि किं स्यात् इत्युक्ते तद्यद् विशेषणम् आत्मनि भासते, यश्च विशेषणसंसर्गो भासते, तयोस्तु ब्रह्मभिन्नत्वात् मिथ्यात्वम् इष्टम्, मिथ्यात्वादेव बाधितत्वम् इष्टम्। तर्हि तयोः अर्थयोः बाधितत्वात् तद्विषयकज्ञानस्य बाधितार्थविषयकत्वम् आयाति। बाधितार्थविषयकत्वम् आयाति चेत् भ्रमत्वम् आयाति। यदि तु तत्त्वमस्यादि महावाक्यजन्यज्ञानस्य शुद्ध ब्रह्म विषयकत्वं स्वीक्रियते तर्हि शुद्धस्य ब्रह्मणः अबाधितत्वात् तस्य ज्ञानस्य अबाधितार्थविषयकत्वम् आयाति। अतएव तस्यैव ज्ञानस्य प्रमात्वम्, न तु सविकल्पकज्ञानस्य प्रकृतस्थले। अबाधितार्थविषयकत्वेनैव ज्ञानस्य प्रमात्वं वाच्यं। तादृशप्रमाज्ञानेन एव अज्ञानस्य निवृत्तिः स्वीकर्तव्या। प्रमया एव अज्ञाननिवृत्तिः, न भ्रमेण इत्यपि नियमो वर्तते। एतदभिप्रायेण ग्रन्थकारैः इदमुक्तं तस्यैव प्रमात्वेन अज्ञाननिवर्तनसामर्थ्यात्। इदञ्च प्रमात्वं कीदृशम् इत्यपि ज्ञातव्यम्। तत्त्वावेदकत्वलक्षणं प्रमात्वम्। यतो हि प्रामाण्यं द्विविधम्, व्यावहारिकतत्त्वावेदकत्वं पारमार्थिकतत्त्वावेदकत्वं चेति। अत्र च पारमार्थिकतत्त्वावेदकत्वलक्षणं प्रामाण्यं विवक्षितम् अस्ति इति अनुसन्धेयम्। तस्यैव प्रमात्वेन अज्ञाननिवर्तनसामर्थ्यात् इति। एतदुपरि एकः प्रश्नः। अयञ्च अखण्डार्थः यः तत्त्वमस्यादि महावाक्यैः प्रतीयते इत्युक्ते लक्षणया सा प्रतीतिर्वाच्या, तर्हि तस्मिन् ज्ञानविषये अर्थे लक्ष्यतावच्छेदकं भासते न वा इति। अयं कीदृशः प्रश्नः इत्युक्ते शक्त्या यदा बोधो जायते तदानीं शक्यतावच्छेदकं प्रकारतया भासते, तर्हि लक्षणया यदा बोधो जायते तदानीं लक्ष्यतावच्छेदकं भासते न वा इति प्रश्नः। प्रश्नकर्तुः आशयः कः इत्युक्ते यदि लक्ष्यतावच्छेदकमपि भासेत तर्हि तस्य बोधस्य अखण्डार्थत्वं न स्यात्। यतो हि कश्चिदंशः प्रकारतया भासते, तर्हि लक्ष्यतावच्छेदकं भासते न वा इति एकः प्रश्नः। उत्तरं किमित्युक्ते लक्ष्यतावच्छेदकं नैव भासते।
यदा स्वरूपं लक्ष्यते तदा तत्र प्रकारतया लक्ष्यतावच्छेदकस्य भानं नास्ति। शक्त्या यदा बोधो जायते तदानीं शक्यतावच्छेदकं यद्यपि प्रतीयते तथापि लक्षणया यदा बोधो जायते तदानीं लक्ष्यतावच्छेदकस्य प्रतीतिं स्वीकृत्य प्रयोजनं नास्ति, तथा अनुभवोऽपि नास्ति। इदम् अस्माभिः घटे घटत्वं वर्तते इत्यादि स्थलेषु अवगन्तुं शक्यते। घटे घटत्वं वर्तते इति वाक्यं यदा मया प्रयुज्यते तदा घटपदस्य व्यक्तिमात्रपरत्वं, तत्र विद्यमानं घटत्वं पुनरपि भासेत चेत् घटत्वविशिष्टे घटत्वं वर्तते इति वाक्यं स्यात्। तथा नापेक्षितम्। पूर्वमेव इदम् उक्तं। भोः पुनः कैश्चित् मेसेज क्रियते न श्रूयते इति का स्थितिः? वस्तुतः न श्रूयते वा? अहम् उच्चैरेव वदन्नस्मि। अस्तु। तत्र पश्यन्तु किं जातं। शक्त्या यदा बोधो जायते तदानीं शक्यतावच्छेदकं भासते, किन्तु लक्षणया यदा बोधो जायते तदानीं लक्ष्यतावच्छेदकं भासेत इति निर्बन्धो नास्ति। कुतः? कारणं ह्यः उक्तमेव, तात्पर्याधीनत्वात् शब्दवृत्तेः। शुद्धे तात्पर्यं यदि वर्तते तर्हि लक्ष्यतावच्छेदकं यत्किमपि तत्र कुतो भायात्? तस्य भानं नैव अपेक्षितं। किञ्च लक्ष्यतावच्छेदकं न भासते इत्येतावता का अनुपपत्तिर्वर्तते? काप्यनुपपत्तिर्नास्ति। पश्यन्तु, अतो न लक्ष्यतावच्छेदकमन्तरेण लक्षणानुपपत्तिः इत्युक्ते प्रश्नः कथं कर्तव्यः? लक्ष्यतावच्छेदकं न भासते चेत् लक्षणा न उपपद्यते खलु? तस्य उत्तरं तथा अपेक्षा नास्ति। लक्ष्यतावच्छेदक भानम् अन्तरेणापि लक्षणा उपपद्यते। कुतः? तात्पर्याधीनत्वात् शब्दवृत्तेः। तदेव अत्र अग्रे प्रकारान्तरेण उक्तं। प्रकृत वाक्यार्थ अनुकूल पदार्थोपस्थितेरेव शक्ति लक्षणा साध्यत्वात्। शक्त्या वा लक्षणया वा तादृशः पदार्थः बोधनीयः यः प्रकृत वाक्यार्थोपयोगी। प्रकृत वाक्यार्थोपयोगी पदार्थः कः इति तु तात्पर्यानुसारेण निर्णेतव्यम्। तर्हि प्रकृत वाक्यार्थ उपयोगी यदि शुद्धं चैतन्यं न कोऽपि प्रकारः तत्र भासेत तात्पर्यानुसारेण, तर्हि शक्त्या वा लक्षणया वा किमर्थं शक्यतावच्छेदकं वा लक्ष्यतावच्छेदकं वा बोधनीयं? नापेक्षितं। तात्पर्यं यत्र वर्तते सः पदार्थः उपस्थापनीयो वर्तते शक्त्या वा लक्षणया वा। प्रकृत वाक्यार्थ अनुकूल पदार्थोपस्थितेरेव शक्ति लक्षणा साध्यत्वात् इति एकः क्लिष्टः घट्टः समाप्तः। इतः परम् अग्रिमः घट्टः। एतावत्पर्यन्तं घट्टद्वयं पठितम् अस्ति। तृतीयः घट्टः। इतः परं कः विचारः इत्युक्ते प्रथमश्लोकस्य पातनिका उच्यते। पातनिका नाम अवतरणग्रन्थः। कथं प्रथमश्लोकः आरभ्यते इत्येतदर्थम् उपोद्घातरूपेण किञ्चित् वक्तव्यं खलु। सः विचारः इतः परम् आरभ्यते। एतावता किम् उक्तम् अस्ति? वेदान्तमहावाक्यानि एव शुद्धस्य चैतन्यस्य प्रमापकानि वर्तन्ते इति विस्तरेण निरूपितं। काचित् शास्त्रीया प्रक्रिया अपि निरूपिता वर्तते। तर्हि इतः परम् एका शङ्का उत्थाप्यते, एकः आक्षेपः क्रियते। कः आक्षेपः इत्युक्ते तत्त्वं पदार्थयोः उपस्थितिः वेदान्तवाक्येभ्यः भवति इति भवद्भिरुक्तं। तत्त्वमसि वाक्यस्य यः अर्थः सोऽपि वेदान्तैकगम्यः, वेदान्तेनैव पदार्थोऽपि बोधनीयः।
वाक्यार्थोऽपि बोधनीयः स च वेदान्तः स्वतः प्रमाणं न वा वेदान्तानां स्वतः प्रामाण्यं वर्तते न वा इति यदि वेदान्तिनां कृते प्रश्नः क्रियते वेदान्तिनः किम् उत्तरं वदन्ति वेदानां स्वतः प्रामाण्यं वर्तते इति वदन्ति तर्हि वेदान्तानां यदि स्वतः प्रामाण्यं वर्तते यदि वेदान्तवाक्येभ्यः तत्त्वं पदार्थयोः उपस्थितिः वाक्यार्थस्य च बोधो भवति तर्हि विचारस्य का अपेक्षा विचारः किम् एकं प्रमाणं वर्तते वा ब्रह्मणि किं प्रमाणं वेदान्ताः प्रमाणं वेदान्तानां परतः प्रामाण्यं यदि स्यात् तर्हि विचारं कृत्वा तेषां प्रामाण्यम् अस्ति इति निश्चेतव्यं स्यात् किन्तु वेदान्तानां स्वतः प्रामाण्यं वर्तते वेदान्तवाक्येभ्यः एव तत्त्वं पदार्थयोः उपस्थितिर्भवति वाक्यार्थस्य च बोधो भवति तर्हि विचारस्य का अपेक्षा किमर्थं विचारः वेदान्तवाक्यं श्रुत्वा झटिति बोधः भवेत् विचारस्य अपेक्षा नास्ति इति प्रश्नकर्तुः आशयो वर्तते पश्यन्तु ननु तर्हि वेदान्तवाक्येभ्यः एव पदार्थोपस्थितौ वाक्यार्थबोधे च सति तस्य स्वत एव प्रामाण्यात् तेन अज्ञान तत्कार्य निवृत्त्युपपत्तौ किं विचारेण इति चेत् वेदान्तवाक्येभ्यः एव पदार्थोपस्थितिरपि भवति वाक्यार्थश्च अवगम्यते अस्तु स च वाक्यार्थः प्रमैव यतो हि वेदान्तानां स्वतः प्रामाण्यं वर्तते तर्हि ब्रह्मविषयकं प्रमात्मकं ज्ञानम् उत्पन्नं चेत् तत् समानविषयकम् अज्ञानं तत्कार्यं च निवर्तते वाक्यं श्रुत्वा ब्रह्म साक्षात्कारो भविष्यति ब्रह्म साक्षात्कारेण च अज्ञान तत्कार्यस्य निवृत्तिर्भविष्यति विचारेण किं तत्र कर्तव्यम् अस्ति कुतः विचारः इति प्रश्नः उत्तरं किम् इति चेत् सत्यम् सत्यम् इति अव्ययं वर्तते सत्यं वद इत्यादिषु यत् सत्यपदं तदन्यत् अत्र सत्यम् इति यदा उच्यते इदमेकम् अव्ययम् अर्धांगीकारं सूचयति भवता पूर्वपक्षिणा यदुक्तं तत्र अर्थं मया अङ्गीक्रियते किन्तु विचारस्य का अपेक्षा विचारो नापेक्षितः इति अयमंशस्तु न अङ्गीक्रियते किम् अङ्गीक्रियते वेदान्तवाक्येभ्यः एव वाक्यार्थबोधो भवति इत्ययमंशः अङ्गीक्रियते वेदान्तानां स्वतः प्रामाण्यं वर्तते इति अयमंशः अपि अङ्गीक्रियते किं नाङ्गीक्रियते विचारस्य अपेक्षा नास्ति इति नाङ्गीक्रियते विचारस्य अपि अपेक्षा वर्तते किन्तु इदं ज्ञातव्यं कश्चिदंशः अङ्गीक्रियते खलु तस्मिन् विषये किञ्चित् वदामि टीकाकारैः इदं लिखितम् अस्ति श्रीकृष्णकृपाकटाक्षैः नितरां शुद्धचित्तस्य न विचारशास्त्रापेक्षा यस्य ईश्वरानुग्रहवशात् अत्यन्तं शुद्धं वर्तते चित्तं तस्य तु वेदान्तवाक्यश्रवणमात्रेण साक्षात्कारो भविष्यति तस्य कृते विचारशास्त्रस्य अपेक्षा नास्ति यतो हि ब्रह्मसाक्षात्कारं प्रति विचारः प्रमाणं न किन्तु वेदान्तवाक्यं प्रमाणं वेदान्तवाक्यं श्रुत्वा झटिति एव तस्य ब्रह्मसाक्षात्कारो भविष्यति विचारं विनैव कस्य उत्तमाधिकारिणः यस्य भगवदनुग्रहवशात् चित्तं नितान्तं शुद्धं वर्तते तस्य तु विचारशास्त्रापेक्षा नास्ति किन्तु अन्ये वर्तन्ते मध्यमाधिकारिणः येषां चित्
चित्ते अधुनापि मालिन्यं भवितुम् अर्हति तेषां कृते विचारशास्त्रस्य अपेक्षा अस्त्येव। एकक्षणम्। पश्यन्तु, ग्रन्थकाराः किं वदन्ति? ननु तर्हि वेदान्तवाक्येभ्य एव पदार्थोपस्थितौ वाक्यार्थबोधे च सति तस्य स्वत एव प्रामाण्यात् तेन अज्ञानतत्कार्यनिवृत्त्युपपत्तौ किं विचारेण इति चेत् सत्यम्। वेदान्ताः यद्यपि स्वतः प्रामाण्यात् निर्विकल्पकम् आत्मसाक्षात्कारं जनयन्ति तथापि तस्य मंदबुद्धीनां वादि विप्रतिपत्तिज संशय प्रतिबंधेन अज्ञाननाशकत्व असामर्थ्यात् उत्तमाधिकारिणां ब्रह्मसाक्षात्कारो भवति झटित्येव अज्ञानतत्कार्याणां निवृत्तिर्भवति। किन्तु मंदबुद्धीनां यः आत्मसाक्षात्कारो भवति तस्य अज्ञाननाशकत्वं नास्ति। कुतो नास्ति? तस्मिन् साक्षात्कारे अज्ञाननाशकत्व सामर्थ्यं नास्ति। कुतो नास्ति इत्युक्ते संशयः तत्र प्रतिबन्धको वर्तते। अयं संशयः कथम् उत्पन्नः? वादिविप्रतिपत्त्या उत्पन्नः। वादिविप्रतिपत्तिज संशयः प्रतिबन्धकः। यावत् पर्यन्तम् अयं प्रतिबन्धकीभूतः संशयः तिष्ठति तावत् पर्यन्तम् अज्ञाननाशकत्वं तस्य ब्रह्मसाक्षात्कारस्य न भवति। अतः ब्रह्मसाक्षात्कारेण अज्ञानतत्कार्ययोः निवृत्तिः कर्तव्या चेत् प्रथमं संशयः प्रतिबन्धकीभूतस्य संशयस्य वारणं कर्तव्यम्। संशयवारणार्थं विचारस्य अपेक्षा अस्ति। पश्यन्तु, वेदान्तवाक्येभ्यः आत्मसाक्षात्कारे उत्पादनीये विचारस्य अपेक्षा नास्ति। आत्मसाक्षात्कारेण अज्ञानतत्कार्ययोः निवृत्तिः यदा कर्तव्या तदानीं प्रतिबन्धको वर्तते अयं संशयः। स च संशयः वादिविप्रतिपत्त्या जायते। वादिविप्रतिपत्तिज संशयस्य निवृत्त्यर्थं विचारस्य अपेक्षा। विचारेण संशये निवृत्ते सति वेदान्तवाक्यानि वेदान्तवाक्यज ब्रह्मसाक्षात्कारेण झटित्येव अज्ञानतत्कार्ययोः निवृत्तिः सम्पाद्यते इति क्रमः अस्ति। पश्यन्तु, तथापि तस्य मन्दबुद्धीनां वादिविप्रतिपत्तिज संशय प्रतिबन्धेन अज्ञाननाशकत्व असामर्थ्यात् विचारेण तु संशयनिवृत्तौ निरपवादम् अज्ञाननिवृत्तिः इति सिद्धान्तः। इदं स्मर्तव्यम्। विचारः कुतः अपेक्षितः? ब्रह्मसाक्षात्कारार्थं न, किन्तु संशयनिवृत्त्यर्थम्। यदा विचारेण संशयस्य निवृत्तिः क्रियते तदानीं निरपवादं विघ्नं विनैव अज्ञाननिवृत्तिर्भवति। तथा च किं संशय बीजभूतवादि विप्रतिपत्ति निरासार्थं विचारः अयम् आरभ्यते। विचारः कुतः आरभ्यते? विचारस्य का अपेक्षा? संशय बीजभूता या वादि विप्रतिपत्तिः। वादिनां विप्रतिपत्तिर्वर्तते। कीदृशी विप्रतिपत्तिः इति अचिरादेव पठामः। त्वं पदार्थः कः इत्यत्र वादिनां विप्रतिपत्तिर्वर्तते। सा च विप्रतिपत्तिः संशयस्य बीजम्। संशयश्च अज्ञाननिवृत्तौ प्रतिबन्धकः। तर्हि अज्ञाननिवृत्तिर्भवेत् चेत् संशय बीजभूतवादि विप्रतिपत्तेर्निरासः कर्तव्यः। तदर्थं विचारस्य अपेक्षा वर्तते।
संशय बीजभूतवादि विप्रतिपत्ति निरासार्थं विचारः आरभ्यते इति। इतः परं त्वं पदार्थे प्रथमं विप्रतिपत्तयः प्रदर्श्यन्ते। पश्यन्तु, तत्र त्वं पदार्थे प्रथमं विप्रतिपत्तयः प्रदर्श्यन्ते। अत्रापि इदं ज्ञातव्यं, तत्पदार्थेऽपि विप्रतिपत्तयः सन्ति, ताः अपि वारणीयाः वर्तन्ते। त्वं पदार्थे अपि विप्रतिपत्तयः सन्ति, ताः अपि विचारेण वारणीयाः वर्तन्ते। तर्हि तत्पदार्थे विप्रतिपत्तिः प्रथमतया निरसनीया किल? त्वं पदार्थे विप्रतिपत्तिः पश्चात् वारयितुं शक्येत। यतो हि शास्त्रस्य तात्पर्यं कुत्र? तत्पदार्थे वा त्वं पदार्थे वा? तत्पदार्थे खलु शास्त्रस्य तात्पर्यं। तत्तु समन्वयात् इत्यत्र अद्वितीये ब्रह्मणि तत्पदस्य यः लक्ष्यार्थः तत्र खलु समन्वयः वेदान्तानां समेषां। तर्हि तात्पर्यविषयीभूतः तत्पदार्थः, तत्र विप्रतिपत्तिः प्रदर्शनीया, विचारेण सा वारणीया इति खलु क्रमः आश्रयणीयः। किमर्थं तर्हि ग्रन्थकारैः त्वं पदार्थे विप्रतिपत्ति प्रदर्शनं प्रथमतः क्रियते इत्युक्ते तत्र किञ्चित् कारणं वर्तते। किं कारणम् इत्युक्ते फलापेक्षयापि फलकामः यस्य इदं फलं भविष्यति सः भोक्ता प्रधानः, अतः अभ्यर्हितः इति मीमांसाशास्त्रेषु मर्यादा वर्तते। तां मर्यादाम् अनुसृत्य आदौ त्वं पदार्थे विप्रतिपत्ति प्रदर्शनं क्रियते। फलं मोक्षाख्यं तच्च शुद्ध ब्रह्मरूपं, किन्तु तत्फलं फलभोक्ता कः? त्वं पदार्थः खलु। मोक्षः कस्य अपेक्षितः? त्वं पदार्थस्य खलु अपेक्षितः। तर्हि फलापेक्षयापि फलकामः मुख्यः, तस्यैव साक्षात्कारद्वारा मोक्षः इत्यतः यद्यपि शास्त्रतात्पर्यं तत्पदार्थे वर्तते, किन्तु शास्त्रीयं फलं तु त्वं पदार्थे वर्तते इति कृत्वा त्वं पदार्थस्य प्राधान्यं दीयते। तदनुसारेण त्वं पदार्थे विप्रतिपत्ति प्रदर्शनं तन्निरासश्च अस्मिन् ग्रन्थे क्रियते इति विचारो वर्तते। पश्यन्तु, तत्र त्वं पदार्थे प्रथमं विप्रतिपत्तयः प्रदर्श्यन्ते। तत्पदार्थस्य शास्त्रतात्पर्यविषयतया अभ्यर्हितत्वे अपि त्वं पदार्थस्य शास्त्रफलमोक्षभागितया ततोपि अभ्यर्हितत्वात्। अभ्यर्हितत्वं नाम पूजितत्वेन प्राधान्यं। कस्य प्राधान्यं? कस्य अभ्यर्हितत्वं? तत्पदार्थस्य अभ्यर्हितत्वं वर्तते, यतो हि शास्त्रतात्पर्यं तत्र वर्तते इति कृत्वा। किन्तु ततोपि अभ्यर्हिततरत्वं, ततोपि अभ्यर्हितत्वं जीवस्य, त्वं पदार्थस्य। कुतः? शास्त्रीयं फलं तेन खलु भोक्तव्यं वर्तते। शास्त्रफलमोक्षः यः वर्तते तद्भाक् कः? त्वं पदार्थः। अतः सः तत्पदार्थापेक्षयापि अभ्यर्हितो वर्तते। तर्हि अभ्यर्हितं त्वं पदार्थम् आदाय आदौ विचारः क्रियते इत्याशयः। तत्पदार्थस्य शास्त्रतात्पर्यविषयतया अभ्यर्हितत्वे अपि त्वं पदार्थस्य शास्त्रफलमोक्षभागितया ततोपि अभ्यर्हितत्वात् इति जातम्। इतः परं क्रमेण त्वं पदार्थे विप्रतिपत्तयः प्रदर्श्यन्ते। आदौ चार्वाकानां मतं तत्र देहाकारेण परिणतानि चत्वारि भूतानि एव त्वं पदार्थः इति चार्वाकाः। इयं शैली तत्र जिज्ञासाधिकरणेऽपि वर्तते, वेदान्तसारादौ अपि वर्तते। आत्मा कः इत्यत्र चार्वाकादीनां किं मतम्? आत्मा इत्युक्ते अहं विद्याकारकप्रतीतिविषयः आत्मा। कः इत्युक्ते त्वं पदार्थः कः इत्यत्र विप्रतिपत्तिः। देहाकारेण परिणतानि चत्वारि भूतानि एव त्वं पदार्थः इति। ओः, भूतानां जडत्वं वर्तते, तेषाम् आत्मत्वं कथं स्यात्, चैतन्यं कथम् आयाति इत्युक्ते तत्रापि चार्वाकाणाम् एका प्रक्रिया वर्तते। यद्यपि भूतानि जडानि, तथापि
यदा देहाकारेण परिणतानि भवन्ति तदानीं तत्र ज्ञातृत्वं चैतन्यं सर्वम् आयाति इति ते वदन्ति। तत्र देहाकारेण परिणतानि चत्वारि भूतानि एव त्वं पदार्थः इति चार्वाकाः। अपरे चार्वाकाः किं वदन्ति? चक्षुरादीनि प्रत्येकम् इत्यपरे, इत्युक्ते क्रमेण चक्षुषः आत्मत्वं, चक्षुरभावे श्रोत्रेन्द्रियस्य आत्मत्वम् इति प्रत्येकम् आत्मत्वं स्वीकुर्वन्ति केचन चार्वाकाः। मिलितानि चक्षुरादीनि इन्द्रियाणि इति अन्ये चार्वाकाः स्वीकुर्वन्ति। सर्वत्र त्वं पदार्थः इति योजनीयम्। इत्युक्ते देहाकारेण परिणतानि चत्वारि भूतानि एव त्वं पदार्थः इति चार्वाकाः, चक्षुरादीनि प्रत्येकम् इति त्वं पदार्थः इति चार्वाकाः, मिलितानि त्वं पदार्थः इति अन्ये इति वर्तते। अस्तु, अपरे चार्वाकाः किं वदन्ति? मनः एव त्वं पदार्थः इत्येके, प्राणः त्वं पदार्थः इति अपरे। एतावत्पर्यन्तं चार्वाकाणामेव मतम्। इतः परं बौद्धानां क्षणिकं विज्ञानम् आत्मा इति सुगताः। सुगताः इत्युक्ते बौद्धाः, तत्रापि बौद्ध एकदेशिनः सौत्रान्तिकाः। सर्वं क्षणिकं क्षणिकम् इति तेषां वादः। तत्र आलयविज्ञानम् अपि क्षणिकं वर्तते। तदेव आलयविज्ञानं त्वं पदार्थः इति तैः उच्यते। क्षणिकं विज्ञानम् आत्मा त्वं पदार्थः इति सुगताः। शून्यं त्वं पदार्थः इति माध्यमिकाः। एतावत्पर्यन्तं बौद्धमतस्य संकीर्तनम्। इतः परं दिगम्बरमतं, जैनमतं, देहेन्द्रियातिरिक्तः देहपरिमाणः इति दिगम्बराः। दिगम्बराः इत्युक्ते आरहताः। जैनाः किं वदन्ति? देहेन्द्रियादि व्यतिरिक्तो वर्तते, किन्तु देहस्य यावत् परिमाणं तत्परिमाणकः कश्चित् वर्तते, देहेन्द्रियातिरिक्तः सः आत्मा वर्तते इति दिगम्बराः वदन्ति। एतावत्पर्यन्तं त्वं पदार्थे नास्तिकदार्शनिकानां मतानि प्रदर्शितानि। इतः परं त्वं पदार्थे आस्तिकानां दार्शनिकानां किं मतम् इति ज्ञातव्यम्। कर्ता, भोक्ता, जडः, विभुः, आत्मा इति वैशेषिकतार्किकप्राभाकराः इति। तत्र आत्मनः जडत्वम् अङ्गीक्रियते वैशेषिकैः, नैयायिकैः, प्राभाकरैः इति पंक्तितः अवगम्यते। किं तज्जडत्वम्? आत्मा जडः इति नैयायिकैरुच्यते वा वैशेषिकैरुच्यते वा इत्युक्ते ज्ञानाश्रयः आत्मा इति तेषां वादो वर्तते। ज्ञानाधिकरणम् आत्मा, न ज्ञानमेव आत्मा। ज्ञानभिन्नः आत्मा। ज्ञानं यत्र समवायसम्बन्धेन वर्तते सः समवायेन ज्ञानाधिकरणम् आत्मा इति तेषां मतं। तर्हि आत्मा न ज्ञानम्, आत्मा ज्ञानभिन्नः, ज्ञानभिन्नत्वं जडत्वम्। अतः तेषां मते आत्मा जडः। तैः तथा न उच्यते चेदपि ज्ञानभिन्नत्वं जडत्वम् इति परिभाषां स्वीकृत्य तेषां मते आत्मनो जडत्वं वर्तते। कर्तृत्वं वर्तते, भोक्तृत्वं वर्तते, जडत्वं वर्तते, विभुत्वं वर्तते। वैशेषिकाः अस्माभिः ज्ञायन्ते, तार्किकाः इत्युक्ते प्रकृते नैयायिकाः, प्राभाकराः अपि ज्ञायन्ते। एतेषां त्रयाणामपि मते त्वं पदार्थः कीदृशः? अस्तु, भाट्टानां मते त्वं पदार्थः कीदृशः? जडः बोधात्मकः इति भाट्टाः। इदं किञ्चित् सम्यक् ज्ञातव्यमस्ति। आत्मा जडः बोधात्मकश्च इति। कथम् एतद् उपपद्यते इत्युक्ते आत्मनः अंशद्वयमस्ति, चिदंशः, अचिदंशः। चिदंशेन बोधात्मकत्वम् अथवा ज्ञातृत्वं, द्रष्टृत्वं, किन्तु अचिदंशः वर्तते। अचिदंशस्य सुखज्ञानादि आकारेण परिणामो भवति। तर्हि यदा ज्ञानाकारेण परिणामो भवति तदानीं बोधात्मकः आत्मा।
यदा ज्ञानाकारेण परिणामो नास्ति तदा जडः आत्मा इति अभिप्रायेण आत्मनः कश्चिदंशः एव ज्ञानाकारेण परिणमते इति स्वीकृतं वर्तते। आत्मनः कश्चिदंशः ज्ञानाकारेण परिणमते, सर्वदा परिणमते इति न, यदा परिणमते तदानीं ज्ञानं तादात्म्येन आत्मनि वर्तते इति वक्तुं शक्यते। तेषां मते तु समवायसम्बन्धो नास्ति, तादात्म्यं ज्ञानस्य आत्मना सह सम्बन्धः। तर्हि बोधात्मकत्वं तादात्म्यसम्बन्धेन आत्मनि आयाति। यदा तु ज्ञानाकारेण परिणामः आत्मनो नास्ति तदानीं सः जडो वर्तते इति अभिप्रायेण जडः बोधात्मकः त्वं पदार्थः इति भाट्टाः इति कुमारिलभट्टपादानां मतम्। इतः परं साङ्ख्यमतं पातञ्जलमतं च भोक्तैव केवलं भोक्तैव केवलबोधात्मकः इति साङ्ख्याः पतञ्जलिश्च। भोक्तैव केवलम् इति कथनेन कर्तृत्वम् आत्मनि नास्ति इति सूचितं। साङ्ख्यानां मते पुरुषः न कर्ता किन्तु बुद्धिरेव कर्त्री, तदविवेको वर्तते इति कृत्वा आत्मनि कर्तृत्वम् आरोपितम्। किन्तु भोक्तृत्वं तु स्वाभाविकम्। पुरुषस्य भोक्तृत्वं स्वाभाविकं, कर्तृत्वम् आरोपितम् इति साङ्ख्याः वदन्ति। पतञ्जलि भगवान् पतञ्जलिश्च तथैव वदति। तस्य पुरुषस्य बोधरूपत्वम् अपि वर्तते, इत्युक्ते ज्ञानरूपत्वं चैतन्यरूपत्वं वर्तते इत्यपि तैरङ्गीकृतम्। भोक्तैव केवलबोधात्मकः इति साङ्ख्याः पतञ्जलिश्च। तर्हि तेषां मते त्वं पदार्थः ईदृशः। इतः परं स्वसिद्धान्तोऽपि विप्रतिपत्तिकोटौ एव निवेश्यते। अविद्यया कर्तृत्वादिभाक् परमार्थतः निर्धर्मकः परमानन्दबोधरूप एव त्वं पदार्थः इति औपनिषदाः। इदमेव वेदान्तमतम्। कर्तृत्वं वा भोक्तृत्वं वा यत् आत्मनि प्रतीयते तत्सर्वम् आविद्यकं, तत्सर्वम् औपाधिकं, न वस्तुतो आत्मनि वर्तते, न वस्तुतः आत्मनि वर्तते। परमार्थतस्तु आत्मा निर्धर्मकः एव। तदेव उक्तम्। अविद्यया कर्तृत्वादिभाक् परमार्थतो निर्धर्मकः परमानन्दबोधरूप एव त्वं पदार्थः इति औपनिषदाः वेदान्तिनो वदन्ति। एवञ्च त्वं पदार्थे नास्तिकानाम् आस्तिकानां च महती विप्रतिपत्तिर्वर्तते। एवं सामान्यतः अहं प्रत्ययसिद्धे चिदात्मनि वादि विप्रतिपत्तिभिः संदिग्धे अहं प्रत्ययस्य आलम्बन विशेष निर्णयाय आह भगवान् आचार्यः। अहं प्रत्ययस्य वस्तुतः आलम्बनं किम् इति निर्णयाय भगवान् शंकराचार्यः इमं श्लोकं पठति। सामान्यतः अहं प्रत्ययसिद्धे विषये विप्रतिपत्तिर्वर्तते। अत एव अहं प्रत्ययविषयः कः इति सन्देहो भवति। तत्र निर्णयः कर्तव्यः। वस्तुतः अहं प्रत्ययस्य आलम्बनं विषयः कः इति निश्चयः कर्तव्यः। तदर्थं भगवान् शङ्करः आह। अयमेव प्रथमश्लोकः। न भूमिर्न तोयं न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेकोवशिष्टः शिवः केवलोऽहम् इति वर्तते। अहम् इत्युक्ते अहं प्रतीति विषयः, अहं प्रतीतेः आलम्बनम्। किम्? एकः अवशिष्टः शिवः एव प्रतीतेः वस्तुतो विषयः। सामान्यतः अर्थं वदामि, यतोहि तत्र विचारो वर्तते। सामान्यतः कः अर्थः प्रतीयते? अहम् इत्युक्ते अहम् इत्याकारक प्रतीति विषयः। सः कः? एकः, अद्वितीयः, एकमेवाद्वितीयम् इति श्रुत्या यः अर्थः विवक्षितः स एव अत्रापि विवक्षितः। अवशिष्टः,
अवशिष्टः इत्यस्य कोऽर्थः ब्रह्मभिन्नं सकलं द्वैतं बाध्यते चेदपि अयम् एकः अवशिष्टः अबाधितस्तिष्ठति। अवशिष्टः इत्यस्य अयमर्थः। शिवः इत्युक्ते मङ्गलात्मकः आनन्दरूपः इति यावत् केवलः निर्धर्मकः एकम् एव अद्वितीयम् इत्यत्र कथम् अर्थः उच्यते अस्माभिः सजातीयभेदरहितः क्षणं स्वगतभेदरहितः सजातीयभेदरहितः विजातीयभेदरहितः भेदत्रयशून्यः अपरिच्छिन्नः इति अयमर्थः केवलः इत्यस्य वर्तते। पश्यामः इदानीं ग्रन्थकारैः कथम् अस्य श्लोकस्य अर्थः वर्ण्यते इति पश्यामः। अस्य अर्थः अहम् अहं प्रत्यय आलम्बनम् अहं प्रत्ययस्य विषयः एकः अद्वितीयः अवशिष्टः सर्वद्वैतबाधेऽपि अबाधितः शिवः परमानन्दबोधरूपः तस्यैव मङ्गलरूपत्वात् केवलः निर्धर्मकः। तेन च किं सिद्धं तेन अद्वितीयः सर्वप्रमाण अबाध्यः परमानन्दबोध एव अहं प्रत्यय आलम्बनम् इति औपनिषत्पक्षः एव श्रेयान् इत्यर्थः। अयमेव पक्षः सर्वमतेभ्यः उत्कृष्टो वर्तते इति आशयः वर्तते। एतदुपपादनीयं चेत् अन्येषां मतं निराकर्तव्यं किल। तत् क्रियते न भूमिः न तोयम् इत्यादिना। पश्यन्तु तदेव वदन्ति एतदुपपादनाय इत्युक्ते वेदान्तमतमेव उत्कृष्टम् अन्यत् मतं निराकर्तव्यं तच्च कथम् इति दर्शयन्ति। एतदुपपादनाय इतरवादिमतानि निराकरिष्यन् प्रथमं देहात्मवादं निराकरोति भगवान् शङ्करः। तर्हि न भूमिः न तोयम् इत्यादिना देहात्मवादस्य चार्वाकप्रणीतस्य निराकरणम् इष्यते। पश्यन्तु तत्रापि अन्वयः सम्यक् ज्ञातव्यः। किमर्थमित्युक्ते विस्तरेण तत्र हेतुः पश्चात् ग्रन्थे आगच्छति अनैकान्तिकत्वात् व्यभिचारित्वात् इति अस्ति। अस्य विस्तरेण अर्थः अग्रे निरूप्यते। अहं तु किं वक्तुम् इच्छामि योजना पदानां योजना सम्यक् कर्तव्या। या भूमिः सः अहं न भवामि यः अहं सा भूमिर्न भवति इति उभयथापि प्रतिज्ञा कर्तव्या। उभयथापि हेतुः योजनीयः। हेतुविषये विचारः पश्चात् भविष्यति। अहं तु इदानीम् अत्र योजनापुरस्सरम् अर्थं वक्तुं प्रायः समयोऽपि समाप्यते मम विषयोऽपि समाप्यते। एतदुपपादनाय इतरवादिमतानि निराकरिष्यन् प्रथमं देहात्मवादं निराकरोति न भूमिः न तोयं न तेजो न वायुः न खम् इति एतावत्पर्यन्तं देहात्मवादं निराकरोति। नेन्द्रियम् इति तु इन्द्रियात्मवादस्य निराकरणं। तर्हि देहात्मवादः एतावता निराकृतः। तत्र अहम् इति सर्वत्र प्रत्येकं नया सम्बध्यते। नयः सम्बन्धः सर्वत्र कर्तव्यः। या भूमिः सा अहं न भवामि अहं भूमिर्न भवामि भूमिः अहं न भवामि इति। या भूमिः सोऽहं न भवामि यः अहं सा भूमिर्न भवति इति च परस्पर तादात्म्याभावो द्रष्टव्यः इति वर्तते। इतः परमेकः विचारो वर्तते। सङ्घातविषये विचारः कश्चित् वर्तते। सः अग्रिमासु कक्ष्यासु अस्माभिः द्रष्टव्यो वर्तते। एतावत्पर्यन्तं प्रथमश्लोक अवतरणपर्यन्तम् आचार्याः पुष्करदेवपूजारीवर्याः अस्मान् उद्दिश्य पाठितवन्तः। तेषां कृते वेदविज्ञानशोधसंस्थानपरतया धन्यवादान् समर्पयामि। अग्रेपि अस्माकं कार्यशालासु अस्माकं सर्वेषां मार्गदर्शनं कुर्वन्तु इति च प्रार्थये। अत्र समापयामः आचार्य। मम अत्र अवकाशं दत्तवद्भ्यः वेदविज्ञानगुरुकुलस्य वेदविज्ञानशोधसंस्थानस्य च
सर्वेभ्यः अधिकारिभ्यः हार्दं कार्तज्ञं विनिवेद्य विरमामः। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुरुवे कमपि प्रयत्नम्। श्रीगुरुभ्यो नमः।